अस्य दत्तात्रेय अष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्म विष्णु महेश्वरा ऋषयः श्रीदत्तात्रेयो देवता अनुष्टुप् छन्दः श्रीदत्तात्रेय प्रीत्यर्थे नामपरायणे विनियोगः ॐ द्रां द्रीं द्रूं द्रैं द्रौं द्रः इति करहृदयादिन्यासौ ध्यानं दिगंबरं भस्मविलेपितांगं चक्रं त्रिशूलं डमरुं गदां च पद्माननं योगिमुनीन्द्रवन्द्यं ध्यायामि तं दत्तमभीष्टसिद्ध्यै लमित्यादि पञ्चपूजाः ॐ अनसूयासुतो दत्तो ह्यत्रिपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यं शान्तो दान्तः कृपानिधिः भक्तप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेषु भुवनेश्वरः वेदान्तवेद्यो वरदो विश्वरूपो व्ययो हरिः सच्चिदानन्दः सर्वेषु योगीशो भक्तवत्सलः दिगंबरो दिव्यमूर्तिर्दिव्यभूतिविभूषणः अनादिसिद्धसुलभो भक्तवाञ्छितदायकः एकोनेको हृद्वितीयो निगमागमपण्डितः भुक्तिमुक्तिप्रदाता च कार्तवीर्यवरप्रदः शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमङ्गलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराणपुरुषो नघः अपारमहिमानन्तो ह्याद्यन्तरहिताकृतिः संसारवनदावग्नि भवसागरतारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्ता यत्रयनिवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नामरूपक्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षणसम्पूर्ण सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहारः सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्धविमोचनः विश्वम्भरो विश्वनाथो जगन्नाथो जगत्प्रभुः नित्यं पठति यो भक्त्या सर्वपापैः प्रमुच्यते
सर्वदुःखप्रशमनं सर्वारिष्टनिवारणं भोगमोक्षप्रदं नॄणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम्। अस्य दत्तात्रेय अष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः श्रीदत्तात्रेयो देवता अनुष्टुप् छन्दः श्रीदत्तात्रेय प्रीत्यर्थे नामपरायणे विनियोगः। ॐ द्रां द्रीं द्रूं द्रैं द्रौं द्रः इति करहृदयादिन्यासौ ध्यानं दिगम्बरं भस्मविलेपिताङ्गं चक्रं त्रिशूलं डमरुं गदां च पद्माननं योगिमुनीन्द्रवन्द्यं ध्यायामि तं दत्तमभीष्टसिद्ध्यै। लमित्यादिपञ्चपूजाः ॐ अनसूयासुतो दत्तो ह्यत्रिपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यं शान्तोदान्तः कृपानिधिः भक्तप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेषु भुवनेश्वरः वेदान्तवेद्यो वरदो विश्वरूपो व्ययो हरिः सच्चिदानन्दः सर्वेषु योगीशो भक्तवत्सलः दिगम्बरो दिव्यमूर्तिर्दिव्यभूतिविभूषणः अनादिसिद्धसुलभो भक्तवाञ्छितदायकः एकोनेको हृद्वितीयो निगमागमपण्डितः भुक्तिमुक्तिप्रदाता च कार्तवीर्यवरप्रदः शाश्वताङ्गो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमङ्गलदायकः निष्कलङ्को निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराणपुरुषो नघः अपारमहिमानन्तो ह्याद्यन्तरहिताकृतिः संसारवनदावग्नि भवसागरतारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्ता यत्रयनिवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नामरूपक्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः
सर्वलक्षणसम्पूर्ण सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहारः सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्धविमोचनः विश्वम्भरो विश्वनाथो जगन्नाथो जगत्प्रभुः नित्यं पठति यो भक्त्या सर्वपापैः प्रमुच्यते सर्वदुःखप्रशमनौ सर्वारिष्टनिवारणौ भोगमोक्षप्रदौ नॄणां दत्तसायुज्यदायकौ पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम्। अस्य दत्तात्रेय अष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः श्रीदत्तात्रेयो देवता अनुष्टुप् छन्दः श्रीदत्तात्रेय प्रीत्यर्थे नामपरायणे विनियोगः। द्रां द्रीं द्रूं द्रैं द्रौं द्रः इति करहृदयादिन्यासौ ध्यानं दिगम्बरं भस्मविलेपिताङ्गं चक्रं त्रिशूलं डमरुं गदां च पद्माननं योगिमुनीन्द्रवन्द्यं ध्यायामि तं दत्तमभीष्टसिद्ध्यै। लमित्यादिपञ्चपूजाः ॐ अनसूयासुतो दत्तो ह्यत्रिपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यं शान्तोदान्तः कृपानिधिः भक्तप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेषु भुवनेश्वरः वेदान्तवेद्यो वरदो विश्वरूपो व्ययो हरिः सच्चिदानन्दः सर्वेषु योगीशो भक्तवत्सलः दिगम्बरो दिव्यमूर्तिर्दिव्यभूतिविभूषणः अनादिसिद्धसुलभो भक्तवाञ्छितदायकः एकोनेको हृद्वितीयो निगमागमपण्डितः भुक्तिमुक्तिप्रदाता च कार्तवीर्यवरप्रदः शाश्वताङ्गो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमङ्गलदायकः निष्कलङ्को निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराणपुरुषो नघः अपारमहिमानन्तो ह्याद्यन्तरहिताकृतिः संसारवनदावग्नि भवसागरतारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्ता यत्रयनिवारणः
लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नामरूपक्रियातीतो निस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षणसम्पूर्ण सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहारः सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्धविमोचनः विश्वम्भरो विश्वनाथो जगन्नाथो जगत्प्रभुः नित्यं पठति यो भक्त्या सर्वपापैः प्रमुच्यते सर्वदुःखप्रशमनौ सर्वारिष्टनिवारणौ भोगमोक्षप्रदौ नॄणां दत्तसायुज्यदायकौ पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम्। अस्य दत्तात्रेय अष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः श्रीदत्तात्रेयो देवता अनुष्टुप् छन्दः श्रीदत्तात्रेय प्रीत्यर्थे नामपरायणे विनियोगः। द्रां द्रीं द्रूं द्रैं द्रौं द्रः इति करहृदयादिन्यासौ ध्यानं दिगम्बरं भस्मविलेपिताङ्गं चक्रं त्रिशूलं डमरुं गदां च पद्माननं योगिमुनीन्द्रवन्द्यं ध्यायामि तं दत्तमभीष्टसिद्ध्यै। लमित्यादि पञ्चपूजाः ॐ अनसूयासुतो दत्तो ह्यत्रिपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यं शान्तोदान्तः कृपानिधिः भक्तप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेषु भुवनेश्वरः वेदान्तवेद्यो वरदो विश्वरूपो व्ययो हरिः सच्चिदानन्दः सर्वेषु योगीशो भक्तवत्सलः दिगम्बरो दिव्यमूर्तिर्दिव्यभूतिविभूषणः अनादिसिद्धसुलभो भक्तवाञ्छितदायकः एकोनेको हृद्वितीयो निगमागमपण्डितः भुक्तिमुक्तिप्रदाता च कार्तवीर्यवरप्रदः शाश्वताङ्गो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमङ्गलदायकः निष्कलङ्को निराभासो निर्विकल्पो निराश्रयः
पुरुषोत्तमो लोकनाथः पुराणपुरुषो नघः अपारमहिमानन्तो ह्याद्यन्तरहिताकृतिः संसारवनदावग्नि भवसागरतारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्ता यत्रयनिवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नामरूपक्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षणसम्पूर्ण सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहारः सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्धविमोचनः विश्वम्भरो विश्वनाथो जगन्नाथो जगत्प्रभुः नित्यं पठति यो भक्त्या सर्वपापैः प्रमुच्यते सर्वदुःखप्रशमनौ सर्वारिष्टनिवारणौ भोगमोक्षप्रदौ नॄणां दत्तसायुज्यदायकौ पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम् इति ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीदत्तात्रेय अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।